అంజావది దశకం విరాట్ పురుష ఉత్పత్తి సాంత్రానందారాహం వ్యక్తావ్యక్తమిదం న కించిదభవత్ ప్రాక్ప్రాకృతప్రక్షయే మాయాయాం గుణసామ్య వివృప్త వికృతౌ త్వయ్యాగతాయాం లయం నో మృత్యుం చ తథామృతం చ సమభూత్ నాహ్నో న రాత్రే స్థితిః తత్రైకస్త్వమశిష్యత కిల పరానంద ప్రకాశాత్మనా కాలః కర్మ గుణాశ్చ జీవనివహ విశ్వంచ కార్యం విభో చిల్లీలారతిమేయుషి త్వయి తథా నిర్లీనతా మాయయుః తేషాం నైవ వదత్య సత్యమయి భోః సత్యాత్మనా తిష్టతాం नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः एवञ्च दिवि परार्थकालविकतौ ईक्षां शुश्रूषात्मिकां बिभ्राणे त्वयि सुक्षुभे त्रिभुवनी भावाय माया स्वयं मायाता खलु कालशक्तिः अखिलादृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विततुः तस्य सहायक्रियाम् माया सन्निहितो अप्रविष्टो पुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बितो विवसिवान् जीवेऽपि नैवापरः कालातिप्रतिबोधितो स्वयं कालातिप्रतिबोधिता च भवता संचोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजत् योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानः स्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमिति उद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहं तत्त्वं महान् खल्वसौ सम्पुष्टं त्रिगुणैस्तमोति बहुलं विष्णोपवत्प्रेरणात् सोऽहं च त्रिगुणक्रमात् त्रिविधताम् आसाद्य वैकारिको भूयस्तैजसतामसाविति भवन् आद्येन सर्वात्मनां देवानिन्द्रियमानिनो कृतदिवा वातार्क कास्यन्विनो वन्नीन्द्राच्युतमित्रगान् वितुविति श्रीरुद्रशारीरकान् भूमन्मानसबुद्ध्यहङ्कृतिमिलच्चित्ताख्यवृत्त्यन्वितं तच्चान्तःकरणं विभो तव बलात् सत्त्वां स एवासृजन् जातस्तैजसगणजतो दशेन्द्रियगुणः तत्तामसात् पुनः तन्मात्रं न पशो मरुत्पुरपते सप्तो जनित्वत्फलात् सप्तात् व्योम ततः ससर्जितविभो स्पर्शं ततो मारुतं तस्मात् रूपमतो महोतचरसं तोयं च गन्धं महीम् एवं माधव पूर्वकलनात् आद्याद्य धर्मान्वितं बोधग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात् एते भूतगणास्ततेन्द्रियगणाः देवाश्च जाता पृथक् नो चेकुर्भुवनाण्डनिर्मितविदो देवैरमीपिस्तथा त्वं नानाविधशुक्तिभिर्नुतगुणः तन्वान्यमून्याविशन् चेष्टः शक्तिमुदीर्यता निकटयन् हैरण्यमण्डं व्यदा अण्डं तत्खलु पूर्वचष्टिचे सलिले अदुष्टत्सहस्रां समा निर्बिन्दन्नत्कृताश्चतुर्दश जगद्रूपं विराटाह्वयं साहस्रैः करपातमूर्तनिवहैः निःशेषजीवात्मको निर्भातोऽसि मरुत्पुराधिपसमां ध्रायस्व सर्वामया गोविन्द गोविन्द।